दर्शनम् देवदेवस्य दर्शनम् पापनाशनम् दर्शनम् स्वर्गसोपानम् दर्शनम् मोक्षसाधनम् दर्शनेन जिनेन्द्राणाम् साधूनाम् वन्दनेन च न चिरम् तिष्ठति पापम् छिद्रहस्ते यथोदकम् वीतरागमुखम् दृष्ट्वा पद्मरागसमप्रभम् नेकजन्मकृतम् पापम् दर्शनेन विनश्यति दर्शनम् जिनसूर्यस्य संसारध्वान्तनाशनम् बोधनम् चित्तपद्मस्य समस्तार्थप्रकाशनम् दर्शनम् जिनचन्द्रस्य सद्धर्मामृतवर्षणम् जन्मदाह विनाशाय वर्धनम् सुखवारिदे जीवादितत्त्वप्रतिदर्शकाय सम्यक्त्वमुख्याष्टगुणाश्रयाय प्रशान्तरूपाय दिगम्बराय देवादिदेवाय नमो जिनाय चिदानन्देकरूपाय जिनाय परमात्मने परमात्मप्रकाशाय नित्यम् शुद्धात्मने नमः अनन्तानन्तसंसारा सन्ततिच्छेदकारणम् जिनराजपदाम्भोजा स्मरणम् शरणम् मम अन्यथा शरणम् नास्ति त्वमेव शरणम् मम तस्मात् कारुण्यभावेन रक्ष रक्ष जिनेश्वर रक्ष रक्ष जिनेश्वर रक्ष रक्ष जिनेश्वर।